अस्मिन् भवतां समेषां स्वागतं सुस्वागतम्। कार्यक्रमो अयम् अत्यन्तं विशिष्टः वर्तते। अद्य वैदिक्या प्रार्थनया वयम् अस्य कार्यक्रमस्य आरम्भं कुर्मः। वैदिकप्रार्थनां करोति अस्माकमेव शोधच्छात्रः दुर्गा पंडा। हरि ओम्। हरि ओम्। हरिः ॐ। श्री गुरुभ्यो नमः। गणानां त्वा गणपतिगुं हवामहे, प्रियाणां त्वा प्रियपतिगुं हवामहे, निधीनां त्वा निधिपतिगुं हवामहे वसो मम। ॐ अभ्यः समृद्धं पृथिवीरसा च विश्वकर्मण समवर्तताग्रे, तस्य त्वष्टा विदधद्रुपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे। वेदाहमेतं पुरुषं महान्तमादित्यवर्णतमः सपरस्तात्, तमेव विदित्वा आतिमृत्युमेति नान्यपन्थां विद्यते यनाय। प्रजापतिश्चरति गर्भे अन्तर्जायमान बहुधा विजायते, तस्य योनिं परिपश्यन्ति धीरात् तस्मिन् तस्पर्भुवनानि विश्वा। यो देवेभ्यो आतपते यो देवानां पुरोहितः, पूर्वो यो देवेभ्यो नमो जातो नमो रुचाय ब्राह्मये। रुचं ब्राह्म्यं जनयन्त देवा अग्रे तदब्रुवन्, यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे। ॐ लौकिक प्रार्थनां करिष्यति अस्माकं शोधच्छात्रा। प्रियं वद। गोविन्देति सदा स्नानं, गोविन्देति सदा जपं, गोविन्देति सदा स्नानं, गोविन्देति सदा जपं, गोविन्देति सदा ध्यानं, सदा गोविन्दकीर्तनं, गोविन्देति सदा ध्यानं, सदा गोविन्दकीर्तनं, सदा गोविन्दकीर्तनं, सदा गोविन्दकीर्तनं। धन्यवादाः द्वयोः शोधच्छात्रयोः कृते। अयम् अवधानसङ्गमः तृतीयपर्यायत्वेन अस्माकं विश्वविद्यालये सञ्चाल्यते। प्रथमः तावत् गतवर्षे सेप्टेम्बर् मासे अभवत्, द्वितीयः कार्यक्रमः अस्मिन्नेव वर्षे मार्च् मासे आसीत्, तृतीयः कार्यक्रमः अयम् अस्मिन् मासे दिनत्रयं यावत् अस्माभिः प्रशिक्षणकार्यक्रमत्वेन अस्माभिः सञ्चालितम्। अद्य तस्य समापनसमारोहे वयं सर्वेपि स्मः। अयञ्च कार्यक्रमः शिक्षामन्त्रालयस्य IKS विभागस्य अन्तर्गततया या परियोजना अस्माकम् आचार्याः सम्पदानन्दमिश्रमहोदयैः प्राप्तः, तदन्तर्गतत्वेन अस्माभिः अयं कार्यक्रमः त्रिवारम् अस्माभिः अस्मिन्नेव विश्वविद्यालये सञ्चालितम् इति महतः प्रमोदस्य विषयः। अस्मिन्नेव कार्यक्रमे पुनरेकवारं भवतां समेषां स्वागतं सुस्वागतं। स्वागतभाषणाय अहं सम्प्रार्थये आचार्यान् सच्चिदानन्दमूर्तिवर्यान्। नमस्सभायै। श्रीमन्मङ्गलधारणं श्रितजगत्वाञ्छावलीपूरणं, कल्याणाभरणं कलावितरणं प्राणं कुसुम्भारुणं, मञ्जीरावरणं महाकविमनः कण्ठे रुहप्रेरणम्, अम्बायाश्चरणं व्रजामि शरणं वाग्वैदुषीकारणं। नमस्सभायै। गुरुभ्यो नमः। राष्ट्रीय संस्कृत विश्वविद्यालयः एवं हरियाणा ऋषिहुड् विश्वविद्यालयः इत्यनयोः संस्थयोः संयुक्ततत्त्वावधानेन अवधानसङ्गमः तृतीयभागः अस्माकं राष्ट्रीय संस्कृत विश्वविद्यालये आयोज्यते।
अस्मिन् कार्यक्रमे समागतेभ्यः सर्वेभ्यः आदौ स्वागतं व्याहरामि। अस्मिन् कार्यक्रमे अस्माकम् आह्वानम् अङ्गीकृत्य समागताः सन्ति अस्माकम् अत्यन्तप्रियतमाः महान्तः विद्वांसः भवन्ति, कुलपतिचराः भवन्ति, आचार्याः तत्र कुलाधिपतयः भवन्ति, ते भवन्ति अस्माकम् आचार्याः वेम्पटिकुटुम्बशास्त्रीमहोदयाः। ते सम्प्रार्थ्यन्ते सभाम् अलङ्कुर्वन्तु इति पुष्पगुच्छेन स्वागतं कर्तुं कुलपतिमहोदयान् सम्प्रार्थे। करतालध्वनिं कुर्वन्तु सर्वेपि छात्राः। एवम् अद्यतनकार्यक्रमस्य तत्र विशिष्टाः आचार्याः भवन्ति, अस्माकं विशिष्टातिथयः भवन्ति। आचार्याः धूलिपालमहादेवन्मणिमहोदयाः। ते सम्प्रार्थ्यन्ते सभाम् अलङ्कुर्वन्तु इति अत्र भवन्ति आचार्याः भवन्ति महोदय। इदानीम् अद्यतन तत्र विशिष्टकार्यक्रमस्य एते आचार्याः गुरवः भवन्ति, तेषाम् अधीने इदानीं शिक्षकगणाः तत्र आगमिष्यन्ति। स्वागतं व्याहरामः। एवमेव अद्यतनकार्यक्रमस्य मुख्य अतिथयः भवन्ति। एवम् अस्माकं सर्वदा विश्वविद्यालयकार्यक्रमेषु सर्वदा यदा वयं प्रार्थयामः समनन्तरमेव ते आगत्य अस्मान् अनुगृह्णन्ति। तत्र डाक्टर् अल्लाडी मोहन् महोदयाः, तान् सम्प्रार्थये सभाम् अलङ्कुर्वन्तु इति। पुष्पगुच्छेन स्वागतं कर्तुं कुलपतिमहोदयान् सम्प्रार्थये। एवं हरियाणा ऋषिगुड विश्वविद्यालयस्य निदेशकाः भवन्ति, अस्य कार्यक्रमस्य मुख्यसंयोजकाः भवन्ति आचार्याः सम्पदानन्दमिश्र महोदयाः। तान् सम्प्रार्थये सभाम् अलङ्कुर्वन्तु इति। पुष्पगुच्छेन स्वागतं कर्तुम् एवमेव अस्मिन् क्रमे अस्माकं शैक्षिकसङ्कायप्रमुखाः भवन्ति, अस्माकं गुरुचरणाः भवन्ति, आचार्याः रजनीकान्त् शुक्लमहोदयाः भवन्ति। तान् सम्प्रार्थये सभाम् अलङ्कुर्वन्तु इति। एवमेव छात्रकल्याणसङ्कायप्रमुखाः भवन्ति, आचार्याः दक्षिणामूर्तिमहोदयाः भवन्ति। तान् सम्प्रार्थये सभाम् अलङ्कुर्वन्तु इति। नानि एकं चेर् स्थापय। एवमेव अस्माकं प्रियतमाः कुलपतयः छात्रवत्सलाः भवन्ति, अस्माकमेव कुलपतयः आचार्याः GSR कृष्णमूर्तिमहोदयाः। तान् सम्प्रार्थये सभाम् अलङ्कुर्वन्तु इति। पुष्पगुच्छेन तत्र अतिथिवर्यान् अन्येभ्यः सर्वेभ्यः आचार्येभ्यः अन्य छात्रेभ्यः सर्वेभ्यः पुनरेकवारं स्वागतं व्याहृत्य विरमामि। अस्माभिः सह विराजमानाः सन्ति प्रशिक्षकाः, शिक्षकाः। दिनत्रयं यावत् चैलेंज रूपेण स्वीकृत्य अत्र आगत्य छात्रान् चित्वा दिनत्रयं प्रशिक्षणं दत्तवन्तः। दिनद्वयं प्रशिक्षणं दत्तवन्तः। अद्य तावत् तैः अभ्यासः अपि कृतः। अतः ह्यः अपि अस्माभिः अवलोकितं किञ्चित् विभिन्नासु भाषासु तैः प्रयासः कृतः। दिनद्वये कियान् प्रयासः कृतः इति अचिरादेव अस्माभिः अवलोक्यते। एते भवन्ति राजमण्ड्रितः समागताः महान्तः पण्डिताः आचार्य महादेवमणिमहोदयाः। तेषां कृते पुनरेकवारम् अभिवन्दनपुरस्सरं स्वागतं करोमि। तेषां शिष्यगणाः सिद्धाः सन्ति। सर्वथा अस्मिन् विश्वविद्यालये काचित् परम्परा विद्यते। यदि समापनसमारोहः भवति चेत् स्वागतभाषणादारभ्य धन्यवादभाषणपर्यन्तम् अस्माभिः अनुसरणं तावत् क्रियते। परम् अस्मिन् कार्यक्रमे विशिष्टा एव रीतिः अस्माभिः अनुसृता। सा रीतिः भवति प्रथमं यासां प्रशिक्षणं जातं तासां सर्वासामपि अत्र प्रस्तुतिः भविष्यति। साक्षात् प्रस्तुतिः अधुनैव क्रियते। घण्टावधानस्य अभ्यासः महोदयेन कारितः। सः च अभ्यासः एताभिः अस्माकमेव छात्राभिः स्वीकृतं। तस्य अवलोकनम् अचिरादेव अस्माभिः क्रियते। अतः अयं च कार्यक्रमः विशिष्टः, यतः आचार्याणाम् आगमनं, तेषाम् अभ्यासः, अपि च अभ्यासस्य प्राप्तिः, ततः तासां प्रस्तुतिः इति कृत्वा चतुर्धा अयं कार्यक्रमः अत्यन्तं विशिष्टः जातः, अवाप्तः इति वक्तुं शक्यते। अतः तादृशीं प्रस्तुतिं वयं सम्प्रति अवलोकयामः। अहं
अस्य राष्ट्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिवर्यान् सम्प्रार्थये। आम् आम्, अस्य कार्यक्रमस्य प्रास्ताविकं किञ्चित् कुर्वन्तु इति। एवमेव अस्य कार्यक्रमस्य मुख्यातिथयः भवन्ति आचार्याः वेम्पटि कुटुम्बशास्त्री महोदयाः। तान् सम्प्रार्थये कृपया वेदिकाम् अलङ्कुर्वन्तु इति, अस्याः प्रस्तुतेः अपि अवलोकनं कुर्वन्तु इति। महोदय कृपया वेदिकाम् अलङ्कुर्वन्तु। आम्, एवमेव गणद्वयम् अत्र अस्माभिः रचितं। तत्र प्रथमः गणः भवति प्रियंवदा, मेघना, संयुक्ता, एवमेव महोदयानां धर्मपत्नी अन्नपूर्णा महोदया। ताभिः अपि शिक्षणम् अत्र प्राप्तम् इति कश्चन विशिष्टः अयम् अंशः। अतः एताः सर्वाः सम्प्रार्थ्यते कृपया उपरि आगत्य वेदिकायाम् उपविशन्तु इति। एवमेव द्वितीयः गणः भवति अस्माकं कुलपतिवर्याणां धर्मपत्नी लक्ष्मीमहोदया, हिरण्मयी, सरयु इति तिस्रः सन्ति। ताः अपि सम्प्रार्थ्यते कृपया वेदिकां प्रति आगच्छन्तु इति। कार्यक्रमे अस्मिन् एते सर्वेपि दिनद्वयात् प्रशिक्षणं प्राप्तवत्यः। सम्प्रति वयम् अवलोकयामः कथं घण्टावधानस्य शिक्षणम् एताभिः प्राप्तमिति। ततः पूर्वम् अस्य कार्यक्रमस्य अमुं कार्यक्रमम् उद्दिश्य अस्मान् उद्बोधयन्तु इति कुलपतिवर्यान् सम्प्रार्थये। श्रीमद्भ्यो नमः। अस्माकं गुरुचरणाः राष्ट्रपतिसम्मानभाजः नानाशास्त्रनिधिष्णाः कुलाधिपतयः कञ्चिमहाविश्वविद्यालयस्य पूर्वतनकुलपतयः अस्माकं शिक्षकाः किं वक्तव्यं तेषाम् अधीने एव वयं छात्रावासाधिष्ठातृत्वेन वयम् अत्र पालिताः। बहुषु कार्यक्रमेषु ते प्रशिक्षणं दत्तवन्तः। अस्माभिः अभिनयकलायामपि तेषां प्रशिक्षणं लब्धम्। अपि च इतः अत्र ततः आगमने ते एव मूलभूताः भवन्ति, मम भाग्यविधातारः भवन्ति आचार्याः वेम्पटि कुटुम्बशास्त्री वर्याः। एतेषां निकटे मया निवेदनं कृतं, तैः यद्यपि बहुकार्यक्रमाः भवन्ति सायं समये आगच्छामि इति। तर्हि मया सम्यक् अस्ति इति मया चिन्तितम्। अद्य प्रातः तैरुक्तम् अधुना मम स्वास्थ्यं तथा समीचीनं नास्ति, भगवता दर्शनार्थं मया गतं, तेन च कदाचित् जलदोषादिकं बहु पीडयति इति मया प्रार्थना कृता, एकवारम् आगत्य आशीर्वादैः अस्मान् अनुगृह्णन्तु इति। एवमेव अस्माकं तत्र सङ्कायप्रमुखाः भवन्ति स्विम्स् विश्वविद्यालयस्य, ते च अल्लाडि मोहन् महोदयाः। एते पुंसां मोहनरूपाः भवन्ति। तत्र वस्तुतः वैदुष्येनापि नितान्तम् अतीव धन्यधन्याः भवन्ति। ते अस्मान् अनुगृहीतवन्तः, सद्यः एव आगन्तुं महान् सन्तोषात् तेषां कृते स्वागतं व्याहरामि। अनन्तरं च सम्पदानन्दमिश्रमहोदयाः, तत्र अस्माकं गुरुचरणाः जानीयुः, सम्पदपि आगतम्, आनन्दोपि आगतः। एतेषाम् आगमनेन अस्माकं न्याक् मध्ये A+ ग्रेड् प्राप्तं ह्यः एव। अतः वयं सर्वदा सामोदं तत्र तान् अभिनन्दामः। वस्तुतः तत्र IKS इण्डियन् नालेज् सिस्टम् मध्ये किं भवति इति यदा चिन्तनं कृतं तदानीम् आन्ध्रीयाणां किमपि वैशिष्ट्यं भवेत् इति चिन्ता आसीत्। तदानीम् आन्ध्रीयाणां वैशिष्ट्यम् अष्टावधानमिति मया तत्र बहुधा स्वारस्ताडम् उच्यते स्म। किन्तु एकदा भवन्तः कुन्दुकुन्दु भारती समये यदा दर्शन ICPR मध्ये तत्र आसीत्, तत्र एकः जैनमुनिः तत्र अवधानं कृतवान्।
तदानीम् अवधानं केवलम् न केवलम् अस्माकं तेषामपि भवति इति अहं चिन्तितवान्। तर्हि तादृशम् अवधानं सर्वत्र समग्रभारते विद्यमानम् एकत्र भवतु इति सङ्कल्पः कृतः। अष्टावधानं कथितः भवति इति एतेषां निकटे मया परामर्शः कृतः। तैः कथितं साङ्केतिकमवधानम् इति एका प्रक्रिया, एवमेव भाषावधानम् इति एका प्रक्रिया। तत्र साङ्केतिकावधाने कोडिङ्ग् डिकोडिङ्ग् भवति, तेनैव च अवधानं कर्तुं शक्यते इति। तस्मिन् विषये इतिहासोऽपि भवति। घण्टावधानस्य प्रादुर्भावविषये अयम् इतिहासः तत्र प्रदर्शकैरेव कथ्यते। अतः आरभ्य अस्य अवधानस्य एतदुपज्ञमिदम् अवधानम् इत्युक्ते मणिशास्त्रिमहोदयानाम् उपज्ञं तेषामेव सुख आविष्कारः भवति। अतः एवं रूपेण निर्णयः कृतः। तत्रापि अवधानानि बहुधा तत्र विभक्तानि। केचन प्रज्ञावधानमिति, स्मृत्यवधानमिति, प्रतिभावधानमिति एवं रूपेणापि भवन्ति। अस्माकं ये तत्र अयमस्ति सच्चिदानन्दमूर्तिः गीतावधानी भवति। यत्र कुत्रापि भवति चेत् गीतायां तत्र वक्तुं शक्नोति। एवमेव तत्र सम्पूर्ण अमरकोशस्य अवधानमपि एका बालिका अत्र करोति, अखिलभारतीयस्तरे गतवती। एवमेव तत्र गतवर्षे अस्माभिः योगसूत्रावधानमपि कृतं। योगसूत्राणि पाणिनीयसूत्राणि तेषाम् अवधानं कथं भवति इति तेनापि आविष्कारः कृतः। ईदृशानि अवधानानि कृत्वा 10 अवधानानि अस्मिन्नेव प्राङ्गणे अस्माभिः दर्शितानि। नाट्यावधानो, एवमेव सङ्गीतावधानो, गीतावधानो, अमरकोशावधानो, गणितावधानो, एतानि सर्वाण्यपि कृतानि प्रथमस्तरे। अनन्तरं द्वितीयस्तरे कदाचित् ततोपि अग्रे भवेत् एकः अयञ्च एवं शृङ्खलाप्रायेण धारावाहिक्रमेणैव इमानि अवधानानि चालनीयानि इति अस्माभिः निर्णयः कृतः। गत मार्च मासे पुनः अवधानसङ्गमः कृतः। मेडसानि मोहन् महोदयः आगताः, एवम् अस्माकम् अलाडि एते माडुगुल नागपण्डितशर्माणः अपि आगताः। एते सर्वेपि आगत्य बहुधा तत्र कृतवन्तः। भाषावधानविषये आन्ध्रभाषा एव मा भूत्, इतरासाम् अपि भाषाणां भवेदिति धिया कदाचित् एभिरेव उत्कलभाषायामपि किञ्चित् अवधानम् आगतमिति तस्मिन् समये किञ्चित् पुरोगतिः अस्माभिः दृष्टा अस्मिन् अवधानसङ्गमे। अस्मिन् वर्षे किमपि कृत्वा दर्शनीयम् इति प्रशिक्षणं कृत्वा किं दर्शनीयमिति एतेषां शरणं गता वयं। तदानीं कृतवन्तः अस्मदुपज्ञम् एकम् अवधानम् अस्ति, तदेव वयं चालयामः इति। वस्तुतः शिशूनपि एते पाठयितुम् ऐच्छन्। शिशवः अधुना तेलुगुभाषां न जानन्ति, अक्षराभ्यासो नास्ति। तेन कारणेन किञ्चित् एते तेलुगुभाषायामेव सङ्केताक्षराणि कृतानि सन्ति। अतः अधुना इदं किं भवति, उमर् एम्पवर्मेण्ट् तदस्ति अधुना इदं वर्षं। तेनैव कारणेन सर्वाः महिलाः एव अत्र आहूताः सन्ति। अपि च अत्र अस्माकं एतासां निकटे एव मया अध्ययनं कृतं। कादम्बरीं पाठितवत्याः एव, न कोलानन्दादिकं ताभिः पडट्लपल्लि मध्ये दृष्ट्या समागताः सन्ति। एतेपि अस्माकम् अत्यन्तं प्रीतमाः गुरवः। एतेषां सान्निध्ये वयं प्रथमं स्वीकुर्मः कथं भवति इति। तत्र आपरितोषाद्वेषां न साधु मन्ये प्रयोगविज्ञानं भवतां सम्मुखं कुर्वन्ति चेत् अस्माकं गुरवः अत्यन्तं सन्तुष्टाः भवन्ति इति ते उक्तवन्तः। भवतां प्रतीक्षामपि कुर्वन्ति। अतः अधुना तद् भवति। वस्तुतः एताः तिस्रः अपि अस्माकमेव छात्राः भवन्ति। इयञ्च तत्र राघवन् महोदयानां पुत्री भवति। प्रियं वद। एते इमे द्वे अपि कुत्र SVBC महोदयस्य भवति। SVBC तत्र भवन्ति। न इयम् अस्माकं राघवन् रङ्गनाथन् महोदयानां पुत्री इयं भवति। भगिनी सच्चिदानन्द अस्माकं गीतावधानिनः भगिनी भवति।
न वस्तुतः एते परिवारीया एव भवन्ति अधुना एका तत्र लुप्ता आसीत् कापि एक्स्ट्रा प्लेरियम् अस्ति एवञ्च भवतामेव वधूः भवति सन्तोषः तर्हि अधुना आरम्भः क्रियते भवताम् आशीर्वादः अपेक्षन्ते ఎవరికి వాళ్ళకా ఈవిడ ఇందులో చెప్తాను తెలుగులో చెబుతాను సరిపోతుంది ఇవ్వండి ఇవ్వండి అందరికీ अस्याः प्रस्तुतेः आरम्भात् पूर्वं भवतां समेषामपि अन्तर्भावः अस्मिन् भवति इति उद्घोषयामि यतः भवद्भिः एकस्यां भाषायाम् एकः शब्दः चित्वा दीयते तद् लेखनाय एषा आगच्छति भवतां पार्श्वे भवद्भिः अस्मिन् पत्रे विलिख्य देयं तदस्माभिः अत्र प्रस्तूयते या जानाति या पश्यति सा घण्टानादं कृत्वा अन्यस्मिन् गणे या उपविशति तान् उद्दिश्य एषा दर्शयति अतः एका दर्शयति अन्या अत्र दृष्ट्वा तत् परिचिनोति कथं कः शब्दः इति अतः भवन्तः तमिळभाषायां कन्नडभाषायां तेलुगुभाषायां यया कयापि भाषया भवन्तः शब्दं विलिख्य दातुं शक्नुवन्ति शब्दे अक्षरत्रयं वा चतुष्टयं भवतु अधिकाधिकं ततोपि अधिकम् अथवा बृहत् शब्दः मास्तु తెలుగు లిపిలో అయితే తెలుగు అమ్మాయిని తీసుకోవాలి ఎవరు తెలుగు వాళ్ళు ఉన్నారు ఒక్కసారి ఇవ్వండి తెలుగు రాస్తావు కదా ఓకే ఏషా ఆగచ్చతి భవంతః యం శబ్దం చిత్వా వదంతి ఏషా తెలుగు భాషయా విలిఖ్య या घण्टानादं करोति तस्याः सविधे साक्षात् गत्वा दर्शयति अन्ये केऽपि न जानन्ति सा शब्दं दृष्ट्वा घण्टानादं करोति तद् दृष्ट्वा अस्मात् गणात् एका परिचिनोति कः शब्दः इति तावत्पर्यन्तम् अस्माभिः तूष्णीं भूत्वा तस्याः प्रस्तुतेः दर्शनं कर्तव्यम् अवगतं खलु अतः इयं प्रक्रिया भवति एतां प्रक्रियाम् अनुसृत्य वयम् अधुना अग्रे गच्छामः గళద్దానగండం మిళద్భృంగషండం చలచారుసుండం జగత్ప్రాణసౌండం కనద్దంతకాండం విపద్భంగచండం శివప్రేమపిండం భజే వక్రతుండం భజే వక్రతుండం సజ్జస్ఫూర్తి విరాజమాన దిశనా లాస్యేందు లాలాటికాం సజ్జస్ఫూర్తి విరాజమాన దిశనా లాస్యేందు లాలాటికాం విద్యుత్కోటి సమాన గాత్ర రుచిరాం విద్యుత్కోటి సమాన గాత్ర రుచిరాం వేదప్రభాశాటికాం మాద్యద్వీక్షణ పుంజికా వివృత పశ్చత్ఫాల భాగ్యోదయాం
మాద్యద్వీక్షణ పుంజికా వివృత పశ్చత్ఫాల భాగ్యోదయాం పద్యార్థ్యాం లేదా శ్లోకార్థ్యాం మణిమానసాబ్జ నిలయాం శ్రీ శాంభవీం భావయే. పద్యార్థ్యాం మణిమానసాబ్జ నిలయాం శ్రీ శాంభవీం భావయే. యస్య కుటుంబం గీర్వాణం యస్య కుటుంబం గీర్వాణం వర్తనం చ సుసంస్కృతం వర్తనం చ సుసంస్కృతం. శాస్త్ర విద్యా మహాప్రాజ్ఞం ఈడే కుటుంబ శాస్త్రిణం ఈడేహం శాస్త్రిణం వరం. శ్రీమంతం ధీమతాం శ్రేష్టం. కృష్ణమూర్తి గారు సామాన్యులు గారు, చాలా వినయ సంపదలు సౌజన్యమూర్తి కనపడతారు, కానీ వారిని ఏ ఒక్క బిందువుని టచ్ చేసినా అందులో కవిత్వము పాండిత్యము కనబడుతుంది మనకి. అంత సామాన్యంగా ఉంటారు వారు. శ్రీమంతం ధీమతాం శ్రేష్టం గొల్లపల్లి కులోద్భవం గొల్లపల్లి కులోద్భవం. వానకి కావ్య సష్టారం, అద్భుతమైన కావ్యం రాశారండి వారు, సామాన్యం కాదు అది. ఒక పట్టాను దొరకదు అది, దాని వ్యాఖ్యానం చాలా అవసరం కూడా. మీకు వినారో లేదో. వానకి కావ్య సష్టారం కృష్ణమూర్తిమహం భజే శ్రీకృష్ణమూర్తిమహం భజే. అవధానం చేయలేదు కానీ మళ్ళీ చేయించలేదు, చేయడానికి సిద్ధంగా ఉన్నారు వాళ్ళు. ఈ ఘంటావధానాన్ని గురించి ఏమండి వారికి ఇంట్లో గంటలో కొట్టిస్తాను, గంట అనేది కొట్టిస్తాను. ఏమంటే ఎవరికో చెప్పకుండా కొట్టిస్తాను. పోనీ శోకం చెప్పడానికి మనకేం పోయింది. సజ్జనం బ్రాహ్మణశ్రేష్టం బ్రాహ్మణశ్రేష్టం సజ్జనం బ్రాహ్మణశ్రేష్టం అల్లాడి అల్లాడి వంశభూషణం అల్లాడి వంశభూషణం మోహన్నామ మహాత్వానం వందేహం వందే మర్యాదపూర్వకం వందే మర్యాదపూర్వకం అని అనుష్ఠుపులో వారి బ్రాహ్మ్యం చూస్తే సాష్టాంగ నమస్కారం చేయబుద్ధి చేస్తుంది. వారు వృత్తి వేరు మన ప్రవృత్తి వేరు. ఆ మనఃప్రవృత్తిని సాష్టాంగ నమస్కారం చేస్తున్న సభాముఖంగా అని తెలియజేస్తూ అవునండి. కనుక కాంచిత్ వాక్యాన్ని లక్ష్మీ మహోదయ వీసీ మహోదయస్య ధర్మపత్ని యశ హిందీ భాషాయాం కాంచిత్ పరిశీవాక్యాన్ని కుర్వంతి ప్రార్థయే. सबको प्रणाम है. हम सब लोग इस शाम को यहाँ एकत्रित हुए इसलिए कि ये घंटावधान सुनने के लिए, वीक्षण करने के लिए, देखने के लिए, सुनने के लिए, आनंद लेने के लिए. ये कैसा शुरू हुआ, कैसे बनाया गया, क्यों बनाया गया, ये सब महादेव मणि जी ने किए हैं. सर गुरु जी, आज मैं भी थोड़ा सा सीखी हूँ, थोड़ा सा इसके लिए बता दूँगी. इसका शुरुआत ऐसा हुआ कि साहब तो बहुत छोटे थे, उनको पिताजी कहानियाँ सुनाई करते थे. सबको होता है ये, कहानियाँ सुनते बच्चे सुनते सुनते भूल जाते हैं. ऐसे कहानी सुन के भूल के बड़े हो गए और 40 साल के हो गए. ऐसे ये अवधान करने लगे सब. तो इनको लगा कि ऐसे कुछ घंटा बजते कुछ और बढ़ाएं, जिसको आनंद और बढ़ाने के लिए कुछ और कर सकते हैं. इसमें क्या करेंगे सोचते सोचते इनको वो कहानी याद आया. इनके पिताजी जो सुनाए थे 40 साल पहले, वो कहानी याद आया. वो कहानी था 100 साल पहले का. 100 साल पहले का कहानी था
इनका गांव के अगल बगल में 2 गांव होता था, 2 गांव थे, एक पिल्लंका नाम का, एक बालांतरम, 2 गांव के बीच का रास्ता 7-8 किलोमीटर था। तो बालांतरम में एक बजाने वाले मतलब बैंड वाले ग्रुप वाले रहते थे। वो ग्रुप वाले कहीं भी शादी के लिए बाजा बजाने के लिए जाते थे। ऐसे ही एक दिन किसी गांव में गए थे, ये पिल्लंका नाम के दूसरे गांव में गए थे। रात की शादी थी, ये लोग सुबह ही पहुंच गए। वहाँ पहुंच के एक जो बाका इतना लंबा सा एक बोरा रहता है ना, बोरा कहते हैं हम लोग तेलुगु में, ये एक बाका, ये बड़ी तेज से आवाज़ आती है जो, वो ऐसे बाका लेकर के कहीं थोड़ा सा दूर जाके खड़े होके बाय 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 करके चिल्ला के मतलब बजाने लगा, बजाता ही रहा, बहुत देर बजाया। तो किसी ने पूछा कि शादी तो रात में है, अभी बजा के क्या कर रही हो, इतना तेज़ी से क्यों बजा रही हो? तो उसने कहा था कि ऐसे हो गया, मैं गांव से आते टाइम में मेरा एक कीमती अंगूठी थी, मैं पहना हुआ था, और वो अंगूठी में नहाते टाइम वही, तब तो बाथरूम वगैरह सब नहीं रहता था, तो बाहर ही नहाते थे। तो एक पत्थर पे रख दिया, ये अंगूठी निकाल के पत्थर पे रख दिया, और भूल के मैं आ गया हूँ। तो इतनी दूर है, अभी जाके वो अंगूठी नहीं ले सकता, या कौवा ले जाता है अंगूठी। बहुत डर लगता था कौवा से पहले ज़माने में, कौवा ये ले गई, कौवा वो ले गई, कौवा ले जाते। ऐसा ना हो, मैं ये बुरा बजा करके मेरी बिटिया से कह रहा हूँ कि वो अंगूठी निकाल के रखो अंदर। तो सब लोग हंसने लगे, इतने दूर से तुम बाजा बजा रहे हो, भूगा बजा रहे हो, वो सुनेगी वहाँ, वो सुन के समझेगी, समझ के निकाल के रखिएगी, पागल हो क्या? सब लोग हंसने लगे। तो ये नहीं है, ऐसा नहीं है, वो निकाल के रखिएगी। ये शादी तो राजा का घर में था, तो ये ऐसे बातें राजा तक पहुंच गया। उसने ऐसे किया, इतनी देर से क्यों बजा रहा है, मतलब वो इसलिए बजा रहा है। तो राजा ने कहा कि जाके पूछ के आओ लड़की से। तो कोई तो जाओ, 2 लोगों को भेजे। तो भेजने से 2 लोग गए घर तक, और उस लड़की से पूछा कि तुम्हारे पापा ने कुछ कहा क्या? तो उस लड़की ने हाँ कहा था। तो क्या कहा था? तो अंगूठी निकाल के रखने को कहे, और मैंने निकाल के रख दिया अंगूठी। तो लाने को बोले क्या? तो नहीं, लाने को तो नहीं बोले। तो वो लोग दोनों आ गए, ये राजा से बताए कि ऐसे ही हुआ है, इनकी लड़की ने वो अंगूठी निकाल के रखी है। राजा बहुत खुश हो गया, और इसको जो बजाया उनको एक थाली भर चांदी का सिक्के एक के दिए, बहुत खुश हो गए। तो इससे क्या हुआ कि ये कहानी से ऐसे इतनी दूर तक हम लोग हवा में कुछ संदेश भेज सकते हैं। ऐसे सुन कर के ऐसे संदेश अर्थवंत बना सकते हैं। ऐसे इनको सूझ आया, और इन्होंने वो बाजे से बजाया, वो सीटी से बजाते, कोई सीटी बजा के भी ऐसे होता था। ऐसे घंटा बजा करके कुछ दूसरे को मुंह से बताने से अलावा समझे किसी दूसरे, ऐसे लगा, और इन्होंने ऐसे बनाए। तो हमको भी ये सीखने को थोड़ा सा भाग्य मिला, थोड़ा सा सीखी हूँ। अब आप लोग सब देखिए और आनंद लीजिए, आशीर्वाद दीजिए। చాలా బాగా చెప్పారమ్మా, రమణీయం రమణీయం. నేను 2-3 వాక్యాలు చెబుతాను. నేను చిన్నప్పటి నుంచి ఏదైనా కొత్తగా సృష్టించాలని ఆలోచన ఉండేది నాకు. ఎప్పుడో మా నాన్నగారు 100 సంవత్సరాల క్రితం మా నాన్నగారు విన్న కథ నాకు నేను 10th క్లాస్ లోపల ఉండగా చెప్పారు. అదేమిటయ్యా అంటే 8 కిలోమీటర్ దూరంలో ఉన్న బాలాంతంలో ఒక సన్నాయి వాయిద్యకారుడు
పిల్లంక గ్రామానికి వెళ్ళి అక్కడ రాజుగారి ఇంట్లో పెళ్ళికి వెళితే సాయంకాలం గుర్తుకొచ్చే ఉంగరం మర్చిపోయాడు. వజ్రపుట ఉంగరం అది. ఆ వేళే ఖరీదంటే ఈ వేళ దాన్ని చెప్పక్కర్లేదు. వెంటనే ఏటిగట్టు ఎక్కి మాకు గోదావరి పక్కనే మా ఊరు కూడా మసకపల్లి. ఏటిగట్టు ఎక్కి శివాలు ఎత్తినట్టు ఊదేస్తాడు. ఎప్పుడైనా అమ్మవారి బోరా చూసారా లేదో, కొమ్ముబొర శృంగనాదం అలా ఊదేస్తుంటే ఏమిట్రా ఎందుకురా అంతగా శివాలు ఎక్కినట్టు ఊదేస్తున్నావు అన్నాడు. వజ్రపుట ఉంగరం వీధిలో స్నానం చేస్తూ రాసి పెట్టి మర్చిపోయినరా, మా అమ్మాయిని తీసి దాచమన్నాను అన్నట్ట. నిజమా? నిజమే. ఒక్కొక్క రాజుగారికి చెప్పారు ఈ విషయాన్ని. ఆ రాజుగారికి ఆశ్చర్యపడిపోయి 8 కిలోమీటర్ల దూరంలో వాళ్ళ అమ్మాయి వింటుందా ఎలాగా? ఆవేళ ఫోన్లు లేవు, ఉత్తరాలు రాసుకుంటే వారం రోజులు పడుతుంది, మనిషిని పంపించేవారు ఆవేళ. ఇంత టెక్నిక్ ఆవేళ ఉందంటే ఎంత ఆశ్చర్యకరం అండి. వెంటనే రాజుగారు 2 సైకిళ్ళు ఇచ్చి రాత్రి పొలాల గట్లు వెళ్ళి అమ్మాయిని అడిగితే, అమ్మ మీ నాన్నగారు నీకేమైనా చెప్పారా? చెప్పారు. ఏమైనా మీకు ఇమ్మన్నారా అంది. చెప్పారు. మీకు ఇచ్చి పంపించమన్నారా అంది. లేదమ్మా దాచావు కదా, దాచారండి, వజ్రపుడంగా దాచారండి, మంట ఇస్తాం లేదు, ఇవ్వక్కర్లేదమ్మా అని వెంటనే వాళ్ళు రాజుగారికి చెబితే ఆ రాజుగారు పరమాశ్చర్యాన్ని పొందేసి చిన్న పళ్ళెల నిండా ₹2 ఆవేళ రాణి కాసుల ₹2 ఉండేవండి. అవి బహుమానంగా ఇచ్చారండి. ఈ కథ మా నాన్నగారు నాకు 15 ఏళ్ళ లోపులో చెప్పారు. నేను అలా బుర్ర పెట్టుకుని మర్చిపోయాను. తర్వాత నాకు 40 ఏళ్ళు 50 ఏళ్ళు వచ్చిన తర్వాత నేను బలాత్కారంగా అవధాన రంగంలో ప్రవేశపెట్టబడ్డాను. ఆ ప్రవేశపెట్టినప్పుడు అవధానాల్లో గణన ఉండేది. అవధానం ఈ లోపల ఎన్ని గంటలు కొట్టాడో ఆ గంటలు చెప్పడం. అందులో ఏముంది, అందులో కొంచెం జాగ్రత్తగా కాన్సన్ట్రేట్ చేస్తే సరిపోతుంది. కానీ అందులో కొత్త ప్రక్రియ ఏదైనా పెడితే బాగుంటుంది. గణనం కాదు, గంట అవధానం అని పేరుతో పెడితే బాగుంటుంది అనుకుని దానిలో ఒక 8 రోజులు కష్టపడి ఒక పళ్ళాన్ని తీసుకుని, నాకు సెలవులు దశాసరాలు వచ్చే సెలవులు తీసుకుని నాకు నేనే కొట్టుకుంటూ నేనే దాన్ని డీకోడ్ చేసుకుంటూ నేనే తయారు చేసుకుని 8 రోజులు చాలా కష్టపడి చెప్పాను, తయారు చేసుకున్నాను. ఇప్పటికి 9 మందికి నేర్పాను. ఇదిగో ఈ వేళ మళ్ళీ 3, 4, 7, 9, 16 మంది అయ్యారు. ఈ ఘంటావధాన విద్య పూర్వంలో ఏ ఫోన్లు లేకుండా ఏ వార్తలు ఎలా వెళ్ళి పౌరాలతో పంపించారు వేరే విషయం. అంత క్లిష్టమైనదా ఆ రోజుల్లో ఇలా చేశారు అంటే మనం దీన్ని ఎందుకు ఉపయోగించుకోకూడదు? ఇప్పటికీ పల్లెటూళ్ళలో పాలనామం వెళ్ళిపోతుంటే ఇక్కడి నుంచి అరుస్తాడు, కిలోమీటర్ దూరంలో పాలవాడు ఆగుతాడు, మళ్ళీ పాలనామం వెళ్ళిపోతే 6 గంటల దాకా తిరిగి రాదు, వీడు వెళ్ళి పాలు పితుకు రావాలి. మా పల్లెటూళ్ళలో ఇవన్నీ ఉండేవండి. దొంగ ఏల ఏమిటో మామూలు ఏల ఏమిటో రాత్రి తెలిసిపోయేది. కంసాలి స్వర్ణకారుడు దెబ్బ కొడితే ఆ దొంగ దెబ్బ కొట్టాడా మామూలు బంగారం కొట్టాడా తెలిసిపోయేది ఆ వేళ. అలా ధ్వనిని బట్టి డీకోడ్ చేసుకునేవాడు ఆ వేళ. అది మనం ఎందుకు మిస్ అవుతాను, ఎందుకు వాడుకోకూడదనే నా తలంపుకి, నా మదనానికి ఇది ఘంటావధానం పుట్టింది. ఈవేళ మా కృష్ణమూర్తి గారి దయ వల్ల ఈ సంస్కృత విద్యాపీఠంలో ఇదివరకు మా అపర్ణ చంద్రిక వచ్చి 20 భాషల్లో ఆ వేళ చేశారు. వీరందరూ కూడా ఇచ్చారు, అంశాలు ఇచ్చారు. మళ్ళీ ఈవేళ ఒక 5 భాషల దాకా అంటే 2 రోజులే శిక్షణ తీసుకున్నారు. ఇంకా వీళ్ళు ఇంకా ప్రాథమిక ఇదే మొట్టమొదటి ఆరంగేట్టిన వాళ్ళు కనుక వాళ్ళని దైవప్రార్థన చేసుకోవాల్సిందిగా సభాభంగం ముందు ప్రారంభం చేస్తూ ఆ తర్వాత गळद्दानगण्डं मिळद्भृङ्गषण्डं चलच्चारुशुण्डं जगत्प्राणशौण्डं कनद्दन्तकाण्डं विपद्भङ्गचण्डं शिवप्रेमपिण्डं भजे वक्रतुण्डम् आम्नायो हृदयायते स्मृतिचयो मेधासुधा भूयते षट्शास्त्रं नयनायते श्वसनता पौराणिकं सौरभम् काव्यौघस्तिलकायते कविबुधस्तोमस्तु जिह्वायते यस्यागात्ररुचिस्तु गानफणितिस्तां नौमि वाग्देवताम् देवी प्रसादसम्प्राप्तं महादेवमणेरिदं घण्टावधानं शृण्वन्तु रसज्ञाः कविपण्डिताः
సభలో చాలామంది మహానుభావులు ఉన్నారు కనుక వారికి నమస్కారపూర్వకంగా ఘంటానాదం చేస్తాను. ఇందులో కొంతమంది నేను నిర్దేశించి అడుగుతాను, వాళ్ళు చెబుతారు. సభలో పెద్దవాళ్ళకి ఘంటానాదం చేస్తాను. ఎవరికి నమస్కారం పెట్టానో వాళ్ళు చెప్పాల్సి వస్తుంది, వాళ్ళ పేరు చెబుతారు. గమనించారా? ఇప్పుడు అన్నపూర్ణ గారు చెప్పండి. वीसी कृष्णमूर्ति जी नमस्ते. वीसी कृष्णमूर्ति जी नमस्ते. नमस्कारशतमिति वक्तव्यं किन्तु सौलभ्यार्थं नमस्ते इति कृतं. सौलभ्यार्थं नमस्ते इति कृतं. घण्टा सौलभ्यार्थं नमस्ते इति कृतं किन्तु नमस्कारम् इति वक्तव्यमेव. మళ్ళీ చూడండి, మళ్ళీ కొడుతున్నా. మీరు చూస్తారా? పక్కనే ఉండండి, మీరు మళ్ళీ అడ్డు వస్తారు. ఇక్కడే చివరి కూర్చోండి. మళ్ళీ కొట్టినా
కుటుంబశాస్త్రం వందే. కుటుంబ శాస్త్రం వందే. ఇక్కడికి పెద్ద గురు వాళ్ళకి ఇద్దరికి నమస్కారం పెట్టుకున్నాం. హిందీలో చెప్పారు, ఇప్పుడు సంస్కృతంలో చెప్పారు. ధ్వని మాత్రం ధ్వనిస్తూ ఏకయేవ. పూర్వం హిందీ భాషాయాం సంకేతః స్పృశితః, ఇదానీం తు సంస్కృత భాషాయాం సంకేతః స్పృశితః. మరొక భాషాభేదోపి నాస్తి, యతః ధ్వనేః భాషాభేదో నాస్తి. ఎవరు చెబుతారు? మీరు ముగ్గురు ఎవరు చెబుతారు? చెప్పగలవా? నువ్వు చెప్పు. సంపదానందజీ. సంపదానందజీ నమస్తే. సంపదానందజీ నమస్తే. ఇక్కడికి వారి కార్యక్రమానికే ఆది పురుషులు కనుక సంపదానంద వారికి నమస్కారం తెలియజేసుకుంటూ, పెద్దలందరికీ నమస్కారం తెలియజేసుకుంటూ, ఇప్పుడు కార్యక్రమాల్లోకి మనం దిగుదాం. కింద నుంచి కాగితాలు ఇస్తారో మీ ఇష్టం. రాశారా? అంటే వాళ్ళ చేత కొట్టించి మీకు చెప్పాలా? ఏం చేద్దాం? అది నెక్స్ట్ పేజ్ చేసేద్దాం. అయితే అది మీరు తీసుకోండి, మీరు కొట్టండి. అయితే అది మీరు ఇవ్వండి. మీరు ముగ్గురు ఎవరో కొట్టండి. మీరు కొడితే వాళ్ళు చెబుతారా? మీ ఇష్టం. అది తీసుకోండి, ఇది నా దగ్గర ఉంచండి కాసేపు. ఇప్పుడు ఎవరు ఇచ్చారండి దాన్ని? కొంచెం మీ దగ్గర ఇంకో మైకులో అనౌన్స్ చేయండి. వారు అనౌన్స్ చేస్తే వారు కరెక్ట్ అని చెప్పాలి. కొడితే కరెక్ట్ అని తప్పు అయితే అలా ఆగమని అంతే తప్ప చెప్పేవద్దు. అదే మళ్ళీ కాస్త సవరించుకుంటాం. ఇది ఆరంగట్టం కదా మరి, అందుకోసం పిల్లలు నాకు అందరూ పిల్లలే కదా మరి, ఎంత పెద్దవాళ్ళు పిల్లలే. ఈరోజు ఒకసారి మళ్ళీ ఎవరు చెబుతే అనౌన్స్ చేస్తారు. ముఖ్య అతిథులు మన డాక్టర్ అల్లాడి మోహన్ గారు మొదటగా ఇచ్చారు పదం. ఇప్పుడు ఆ పదాన్ని వాళ్ళు ప్రదర్శిస్తారు. అది నించుని కొట్టండి, నించుని కొట్టండి. ప్రియమద సూర్యోదయం. సూర్యోదయము. ఓకే, థ్యాంక్ యూ వెరీ మచ్. ఈసారి ఇంకోటి అటు ఇవ్వండి, వారు కొడతారు, వీళ్ళు చెబుతారు. अस्माकं शैक्षिकसङ्घाय प्रमुखाः आचार्यः रजनीकान्त् शुक्लमहोदयः सन्ति. तैः दत्तः शब्दः अयम्. ఓకే, ఎవరు కొడతారు? సరే మేడం.
అదే ఇంకోసారి అమ్మాయి కొడుతుంది. అదే ఆ సౌండ్ కొంచెం తగ్గింది, మరి ఇంకో ప్రియం అది కూడా కొడుతుంది. సౌండ్ కొంచెం తగ్గింది కదా అందుకు. ఇప్పుడు ఇందులో చిత్రం ఏంటంటే చిన్న సంకేతం అండి. ఇప్పుడు కా ఉంది అనుకోండి, ఒక అక్షరం కొట్టాలంటే హల్లు కొట్టాలి, అచ్చు కొట్టాలి. కా కొడితే కా మీద ఇంకో ధ్వని చేస్తే అక్షరం మారిపోతుంది. హారం ఉందనుకోండి, ప్రా చేర్చండి ప్రహారం అయిపోతుంది. సమ్ము చేస్తే సంహారం అయిపోతుంది. వీ చేస్తే విహారం అయిపోతుంది. అలాగా ఒక ధ్వనికి ఇంకో ధ్వని యాడింగ్లో చిన్న ధ్వని తగ్గినా పెరిగినా అర్థం మారిపోతుంది. అందుకే ఈ సౌండ్ తగ్గింది కనుక మళ్ళీ కొడుతోంది. వాళ్ళు గుర్తించారు, ఏం సందేహం లేదు. మళ్ళీ ప్రాక్షజన మోదనాయ ఆమోదనాయ మళ్ళీ కొడుతోంది. అంతేనా? ఇందాక కొట్టింది ఇప్పుడు మళ్ళీ కొట్టారు అమ్మాయి. రావట్లేదా? మంగళం. మంగళం. ఓకేనండి. అయ్యా శుక్లా గారు, ఓకే, థ్యాంక్ యూ వెరీ మచ్. నెక్స్ట్ ఇంకోటి ఇటు ఇవ్వండి, ఇటు ఇవ్వండి. ఆచార్యైః సంపదానందమిశ్రవర్యైః ప్రదత్తः అయం శబ్దः. సరయు నువ్వు కొట్టమ్మా. సౌండ్ తగ్గుతుంది అందుకు. అంత అలా కాదు, కొంచెం సౌండ్ చేయండి. ఇందాక మళ్ళీ ఎందుకు కొట్టించాను? ఒంటికి తగిలించడం అది అలా. అదేమిటి సౌండ్ రావట్లేదు? కొన్ని గట్టిగా కొట్టమ్మా. ఈ ప్లేట్ తీసుకో. అవునంటారా? ఆ ప్లేట్ తీసుకో. హాయ్ ఇంకా తగ్గించేసావు నువ్వు. సరే మళ్ళీ కొట్టు. ఇలా చూడమ్మా, ఇలా గట్టిగా కొట్టు కొంచెం. చెయ్యి తగిలిస్తుంది అనుకో, లోపలికి తగలకూడదు చెయ్యి. కొట్టు కొంచెం నెయ్యి. అన్నపూర్ణ గారు ఇలా అయిపోయింది అంటే కొంచెం గ్యాప్ ఇవ్వాలి. ఎవరు చెప్తారు? అవధాన సంగమం. అవధాన సంగమం అలా కొట్టావా? నేనైతే మొత్తం అవధాన హాలంతా గంగిలిపోయి కొడతాను. ఎందుకు నీకు అంత సౌండ్ తగ్గుతోంది? ఆ మాట కూడా నెమ్మదిగానే ఉంటుంది. ఆ భర్త చాలా ఆనందిస్తాడు. సరే అటు ఇవ్వండి.
डाक्टर् डी ज्योति महोदय शब्दम् अमुं दत्तवती. జ్యోతి మహోదయ आगता वा अत्रैव उपस्थिता अस्ति. కుటుంబ శాస్త్రి గారు మాట్లాడతారు మళ్ళీ కొనసాగిద్దాం ఏమండి. అది ఈ మధ్యలో చేయండి. ఈ మధ్యలో చేస్తే అందుతుంది. మేడం గారు యోగా మేడం కనుక యోగము ఇచ్చి ఏమిటండి ఆవిడ యోగా మేడం గారు అందుకని యోగము ఓకే. ఈసారి ఇటు ఇవ్వండి. హిరణమయ్య కొడుతుంది. కొట్టిన తర్వాత వాళ్ళు చెబుతారు. ఆ తర్వాత మీరు మాట్లాడతారు. ఇంకా ఉంది, ఎంతసేపైనా చేయొచ్చు. మీ టైం చూడండి, మీ టైం బట్టి చేద్దాం. తర్వాత హిందీ ఒకటి, ఇంగ్లీష్ ఒకటి, తమిళం ఒకటి, కన్నడం ఒకటి. హిందీ, ఇంగ్లీషు, తమిళం, కన్నడం, సంస్కృతం ఈ 6 పదాలు కూడా కొంచెం ఇప్పించండి. శ్రీవాణి. వెరీ గుడ్. శ్రీవాణి छात्र कल्याण संघाय प्रमुखाः आचार्य दक्षिणामूर्ति महोदयेन दत्तं. दक्षिणामूर्ति महोदय इतः परं महोदयः कुटुम्बशास्त्र महोदयः यत्किञ्चित् वाक्यानि आशीर्पूर्वकानि वदन्तु. श्री वेंकटाचलाधीशं श्रितचेतन मंदारं श्रीनिवासमहं भजे. गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः. सदाशिवसमारम्भां शंकराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्. आषाढ़ शुक्ल एकादशी शयनेकादशी इति प्रसिद्धा. तेलुगुदेशे तोलि एकादशी इति कथयामः. यत्र श्रीमहाविष्णुः निद्राम् आरभते कार्तीक शुक्ल एकादशी पर्यन्तं मासचतुष्टयमेतद् अत्यन्त पावनम् अत्यन्त पवित्रं. श्रीजगन्नाथः अद्यैव पुनः श्रीमन्दिरं प्रति प्रस्थास्यति गुण्डिचातः. अति विशिष्टं पर्वदिनमद्य. अत्र उपस्थितेभ्यः अवधान परमगुरुभ्यः परापरगुरवोऽपि यतोहि इदानीं एतेषां सकाशात् ये अधीतवन्तः तेषामपि शिष्याः तेषामपि शिष्या जाताः. एवञ्च इदानीं ते गुरवः एकया दृष्ट्या परमगुरवः एकया दृष्ट्या परापरगुरवोऽपि. आन्ध्रदेशे अद्यत्वे
अवधानिनः बहुसंख्याकाः सन्ति, किन्तु अवधानकलायाः शिक्षकाः ये प्रतिभाशालिनः छात्रान् अस्यां कलायां नयन्ति, कृतार्थांश्च कुर्वन्ति, तादृशाः अतिविरलाः न सन्ति इत्येव अद्वितीया एव महादेवमणिमहाभागाः। एतेषां न्यूनातिन्यूनम् एतेभ्यः कलामेतां नाम एते घण्टा अवधानकला इव न, अहं तु कथयामि तेलुगु अष्टावधान शतावधानकला भाषावधानकलाम् अधिकृत्य कथयामि। उपदशजनाः एतेभ्यः स्वीकृत विद्याः मया अदृष्टाः बहवो भवेयुः। अतः एते अन्नपूर्णा महाभागा महादेवमणिमहाभागा पुण्यदंपती, सापि संस्कृतविदुषी, एते तु गुरवः अवधानकलायाम्। एतेषामेव मार्गदर्शने इमां कलाम् अभ्यस्य अद्य दक्षिणाम्नाय श्री शृंगेरी शारदापीठे विराजमानानां जगद्गुरूणां विधुशेखर भारती स्वामी पादानां मनोहरति कश्चित् उपविंशतिवयस्कः बालकः। तादृश प्रौढिमा तत्र वर्तते। अतः तेभ्यः अहं यथोचितान् अभिवादान् प्रकटयामि। अत्र सभायाम् उपस्थिताः एतत् विश्वविद्यालयस्य कुलपतिमहाभागाः बहु उक्तवन्तः। सौभाग्यमेतत् भवति, संयोगवशात् जीवने यथा काष्ठं काष्ठेन संयुक्तं भवति प्रवाहकारणात्, तदनन्तरम् एवमेव वियुक्तमपि भवति इति सांसारिकी कथा वर्तते। तद्वत् योगायोगेन अहं यदा अध्यापकः तेऽपि तदा अध्ययनार्थम् आगताः इति तावन्मात्रेण गुरुत्वं न सिद्ध्यति। एते स्वयं गुरवः बहु प्रज्ञाशालिनः, अतीव प्रौढकवयः, तेलुगुभाषायां संस्कृतभाषायामपि। बहुवारमहं मम लेखनावसरे संशयान् अधिकृत्य तेषामेव सकाशे अपमार्जयामि स्म। अहं कदाचित् लिखामि चेत् एतेपि मम अड्वैजर्स् मध्ये भवन्ति। सार् एवं लिखितवान्, एतत् किं साधु इति पृच्छामि चेत् ते ओके कुर्वन्ति। तथा त्रिचतुरान् स्थापयित्वा इव अनन्तरं प्रकटयामि, नो चेत् तत्र न्यूनता भवति। अतः साहित्यविद्यायां, कवित्वधारायां, तेलुगुसंस्कृतकविताधारायामपि प्रतिभाशालिनः, अपि च अस्य विश्वविद्यालयस्य कुलपतिमहाभागः GSR कृष्णमूर्तिमहाभागः, एवं सधर्मपत्नीकाः लक्ष्मीमहोदयाभ्यः अपि अहम् अभिनन्दनं करोमि। एवम् अस्माकं मध्ये मोहन् महाभागाः सन्ति। एतेषां डिसेप्टिव् अपियरेन्स् इति उच्यते। नाम यत् अपियरेन्स्, यः आकारः इतरान् भ्रामयति, एते अनेन वेषेण स्विम्स् मध्ये गच्छन्ति चेत् तत्र सामान्यजनाः ये आगताः, एते केऽपि आगताः किमर्थमपि केनापि कारणेन आगताः इत्येव चिन्तयन्ति। यावत्पर्यन्तं ते स्वकीयप्रकोष्ठे न प्रविशन्ति, प्रवेशसमये ये द्रष्टारः ते एव अभिजानन्ति ओ इमे वैद्याः इति, इतरे तु यङ्कमपि चिन्तयन्ति। तादृशसंस्कारशालिनः, अतीव वाग्मिनः, सहृदयाः, संस्कारः अस्माभिः इदं तु सर्वैः विद्यार्थिभिः शिक्षणीयम्। वयं पठामः यत्किञ्चित्, कुशला भवामः यत्र कुत्रचित्, कार्यं कुर्मः यत्किञ्चित्, उदरपोषणार्थं यत्किञ्चित् करणीयं करिष्यामः। किं कुर्मः? अस्मदपेक्षितम् अस्मन्निरीक्षितं कार्यं न प्राप्तं चेत् कार्यान्तरमपि कुर्मः। उदरं तु पोषणीयं वर्तते, परन्तु स्वकीयसांस्कृतिकमूलानि न परित्यजामः। स्वसम्प्रदायः कः? स्वसम्प्रदाये वेशभूषा तिलकधारणा इत्यादि याः पद्धतयः पितृपितामह परम्परया अस्माकं पर्यन्तम् आगताः, तेषां परिपालनकरणम् अस्माकं दायित्वं वर्तते। नो चेत् एवमेव गतानुगतिकरूपेण वयम् एवमेव चलामः तर्हि अस्माकं पृथक् अभिज्ञानं किमपि
भवितुं नार्हति। एतद् आवश्यकम्। अतः कृपया शिक्षकाः युवानः अत्र सन्ति, ते सर्वे इदं स्वीकुर्वन्तु। किं वदामि अहं न जानामि। सम्पदानन्दमिश्रमहाभागाः अत्र सन्ति। एतदपि योगायोगरूपेणैव अहं पाण्डिचेरी विश्वविद्यालये अध्यापकः आसम्। ते तदानीं मत्सकाशे MPhil कृतवन्तः, तावन्मात्रमेव। परन्तु तदानीमेव उपलक्षितं मया एकं विषयं दत्तवान्, किञ्चित् कठिनमेव विषयं दत्तवान् अहं। किञ्चित् अहं टास्क् मास्टर् अस्मि, स्वयमपि अधिकं टास्क् करोमि, इतरेभ्यः अपि अहं सामान्यरूपेण करुणा अनुकम्पा इति अन्यत्र, अत्र तु यथा यत् करणीयं तत् करणीयमेव। मम कार्यकरणे अपि अहं तथैव, यावत्पर्यन्तम् अहं न तृप्यामि तावत्पर्यन्तं न प्रकटयामि। अतः किञ्चित् कठिनमेव विषयं दत्तवान्। एकवारमपि परामर्शार्थं मत्सकाशे नागतः एषः। उत्तमोत्तमं प्रबन्धं विलिख्य आनीतवान्। चकितोऽहमासं पठामि, सर्वं सम्यक् रूपेण तथा प्रज्ञा गुरुभिः सम्यक् शिक्षितः, स्वकीयप्रज्ञया च अत एव इदानीं सुमहति पदे वर्तते, कौलपत्यम् अपि धरति, तथापि स्नेहम् अद्यापि रक्षति इति अस्मादृशानां सौभाग्यं तत्। किं वक्तव्यमत्र न जाने। अत्र अन्येपि बहवः विद्वांसः, सभासञ्चालिका महोदया, छात्राः, अध्यापकाः, दक्षिणामूर्ति, रङ्गनाथन्, शुक्लमहाभागाः सन्ति, अन्येपि बहवः अत्र सन्ति। सर्वान् यथोचितम् अभिनन्द्य किं वक्तव्यमिति न जानाम्यधिकं। विषयद्वयं कलायाः अस्याः सन्दर्शनावसरे अनुभूतं मया, अपि च एतैः श्राविता कथा इतोपि गम्भीरा वर्तते। सापि यथार्थकथा न कल्पितकथा नास्ति। घण्टातः अपि कठिनं तत् दूरद्वारा ध्वनीनां प्रेषणम् अक्षरस्य प्रत्याम्नायरूपेण घण्टापेक्षयापि कठिनं। किञ्चित् आलोचयन्तु। तत् शृङ्गी एवं रूपेण भवति खलु, तत्र नादस्य बहिरागमनमेव कष्टं। लघुनादः तत्र नैव भवति, दीर्घतम नाद एव तत्र बहिरायाति। तादृश माध्यमेन, वाद्यस्य माध्यमेन पिता पुत्रीं शिक्षितवान् इत्युक्ते सा पुत्री कियद्दूरं प्रगल्भा वर्तते, अपि च महार्घं रत्नं प्राप्तम् इत्युक्ते किञ्चित् अस्माभिरालोचनीयम्। एतदेव नेटिव् टेक्नालजि इति वदामः। अस्माकं स्वदेशीय विज्ञानसम्पत्तिरस्ति। यत्किञ्चित् टेक्नालजि विना अद्यैव टेक्नालजि आगतमिति भ्रमे वयं न भवेम। मॉडर्न एजुकेशन अभिनवविद्यापरम्परायाः अभ्यास अनन्तरं वयं चिन्तयामः सर्वम् एतस्मादेव अस्माभिः प्राप्तमिति। सत्यम्, अद्य तु पश्यामः अद्यतनस्थितौ तथैव तत् सत्यमपि वर्तते। परन्तु पृच्छामि, सहस्रभ्यः वर्षेभ्यः प्राक् निर्मितम् एकं मन्दिरं, देवालयं, बृहदीश्वरालयम् अद्यापि तथैव वर्तते। आगामि सहस्रवर्षपर्यन्तमपि भविष्यति। किं टेक्नालजि विना साध्यमभवत्? टेक्नालजि किमिति वयं न जानीमः। वयं न जानीमः इति कारणात् टेक्नालजि नास्ति इति न। इदानीं रामसेतुः अपि नासा द्वारा सुनिश्चितं वर्तते। एक्साक्ट् रूपेण चित्राणि आगतानि। अद्य श्वः कोऽपि प्रेषितवान् वाट्साप् मध्येन चित्राणि, इस्रो जनाः अपि अङ्गीकृतवन्तः। तर्हि यत्किञ्चित् टेक्नालजि विना कथं तदभवत्? तदपि टेक्नालजि। न केवलं तत्, बहुत्र टेक्नालजि बहुविधं वर्तते। आसीत् तत् नेटिव् टेक्नालजि इति। तत् केन कारणेन मॉडर्न एजुकेशन आगमनेन लाभोपि जातः, महती विनष्टिरपि जाता। पारम्परिकविद्यानां लोपः, अनन्तरं तत्र दृष्ट्यभावः। इदानीम् अस्मदादीनामपि दृष्ट्यभावः।
इदमिदानीम् IKS द्वारा कश्चन प्रयासः क्रियते पुनः तत्र दृष्टिः दातव्या इति किम् अधिकं वक्तव्यं पाणिनेः अष्टाध्यायी निर्माणप्रक्रिया पूर्णतः सङ्गणक कोडिङ्ग् प्रक्रियाम् अनुसृत्य वर्तते इति सर्वैरङ्गीकृतम् इदानीं सर्वत्र उद्घोषयन्ति माहेश्वरसूत्राण्यपि अष्टाध्यायी सूत्राण्यपि आ इत्यनेन कृतम् आश्चर्यं यद्वर्तते तत् बुद्धिः क्षणेन नश्यति समग्रप्रक्रियायाः मिथ्यात्वकथनार्थं का प्रक्रिया आश्रिता तच्च सूत्रं सर्वान्तमिति कृत्वा सर्वसूत्रेभ्यः सर्वैरेव सूत्रैः बाधितं भवति। तर्हि सर्वैरेव सूत्रैः बाधितेन सूत्रेण किं साधयितुं शक्यते? तेनापि ते सूत्रेण किमपि साधनीयं, नो चेत् सूत्रं न भवति। अतः एकवारं विचारयन्तु। इदानीं सरलतया व्याख्यानं कुर्मः। एतत् महर्षेः बुद्धौ कथं प्रतिभातमासीत्, कां प्रक्रियां टेक्नालजीम् आश्रित्य प्रतिभातमासीत् इति भवद्भिः विचारणीयम्। इति सूत्रम् अतिविलक्षणं सूत्रं। विवृतमनूद्य संवृतं वा संवृतमनूद्य विवृतं वा विधीयते। व्यवहारे संवृतं खलु, विवृतमनूद्य संवृतं विधीयते। इत्युक्ते अकारस्य विवृतोच्चारणं न करणीयं। दाक्षिणात्या वयं विवृतोच्चारणं कुर्मः, आन्ध्राः तमिळाः इत्यादयः। वस्तुतः तत् दुष्टं। किञ्चित् ओडिस्सा बेङ्गाल् उत्तरदेशीयानाम् उच्चारणमेव शास्त्रसम्मतं वर्तते। तत्र संवृतोच्चारणम् अकारस्य करणीयं। वयं किञ्चित् अकारस्य विवृतोच्चारणकरणे अभ्यस्ताः। साधनम् इदानीं तत्र न गच्छामः। न किं वदामि इत्युक्ते, अपि च भगवत्पादाः एकमंशं प्रतिष्ठापयितुम् अनुस्यूततया 20 वाक्यानि उदाहरन्ति। सपोर्ट् रूपेण एकेन वाक्येन तैः कोऽप्यर्थः न स्थापितः। न्यूनातिन्यूनं 5 वाक्यानि भवन्त्येव। नाम इदं सर्वम् अद्य अस्माभिः द्वितीय कोटेशन् कृते बिब्लियोग्रफी द्रष्टव्यं, लैब्ररी मध्ये उपविश्य एन्सैक्लोपीडिया द्रष्टव्यम्, एतत् तत् तन्त्राणि अथवा गूगुल् गुरुः वर्तते मध्ये, तं पृष्ट्वा एतावत् दूरं क्लेशम् अनुभवामः। ते तु सरलतया सर्वं लिखन्ति। अतः का टेक्नालजी आसीत्, कापि कला आसीत्। अतः इदानीं कथा महत्सु अतिविचित्रा कथा, तत् कथा प्रभावः एतेषां सीरियस्नेस् तत्र भवन्तः पश्यन्तु। कथाः बहु श्रुतवान् अहमपि, भवन्तोपि, परन्तु ताभिः कथाभिः अस्मदादिभिः किमपि प्रयोजनं न प्राप्तम्। एतैः तया कथया एव प्रयोजनं किञ्चित् प्राप्तम्। एवं खलु? तर्हि सर्वत्र श्रद्धा निष्ठा आवश्यकी। श्रद्धावान् लभते ज्ञानं। ज्ञानस्य प्राप्तौ श्रद्धा कारणं भवति। अतः एतैः एषा कला साधिता, अतीव विचित्रा, निर्दोषरूपेण एतावत्पर्यन्तं गता, इतः परमपि गमिष्यति। परन्तु किञ्चित् अत्र एकं वदामि, टेलिग्राफिक् कोडिङ्ग् अपि प्रायः एतत् समानमेव। तत्रापि टक् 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 टका टक् टक् इति लाङ्ग् अण्ड् शार्ट् अण्ड् कोडिङ्ग्स् वर्तन्ते। ते उपविश्य पूर्वम् अद्यत्वे टेलिग्राम् केपि दृष्टवन्तो वा? न, एते सर्वे टेलिग्राम् नाशानन्तरं जाताः। टेलिग्राम् इत्यस्य नाशानन्तरम् एते जाताः, अतः एते न जानन्ति। एकं टेलिग्राम् इति आसीत्, तेषु दिवसेषु मोबैल् इत्यादि नासीत्। तत्र एकं सन्देशं यच्छामश्चेत् एकः जनः उपविश्य तत्र मोर्स् कोड् इति तत् कोडिङ्ग् मध्ये प्रायः इदमेव समान अहमपि दृष्टवान्। तत्र स्थानविशेषोऽपि वर्तते। ध्वनेः मन्द्र तार तारतर भेदोऽपि वर्तते। स्थानप्रयत्नसाम्यमपि, यथा मुखे स्थानप्रयत्नसाम्यं पाणिनिना कथितं, तद्वत् एतैरपि प्रयत्नः स्थानं च रक्षितं।
तद्वारा संकेतः जायते। दर्शनम् आवश्यकं वा विनापि दर्शनं भवितुमर्हति। ताडयितृ जनम् अदृष्ट्वा इदानीम् आवश्यकं परन्तु सः बूराजनः न दृष्टवान्, दर्शनं विनापि प्राप्तवान्। अतः अनन्तरम् अवधानप्रक्रिया विषये नाम कथनस्य तात्पर्यं भारतीयमनीषा तावत् स्वयं एक कंप्यूटर एव वर्तते। वस्तुतः भगवता दत्तं कंप्यूटर अत्र सूपर् कंप्यूटर वर्तते। एतत् सूपर् कंप्यूटर इत्यस्य सहस्रांशः अपि न भवति अस्माकं सूपर् कंप्यूटर यत् वैज्ञानिकैः निर्मितं। मन्दतमस्य पुरुषस्य मूढतमस्य पुरुषस्यापि यत् मस्तिष्कं वर्तते तस्यापेक्षयापि सूपर् कंप्यूटर अवरं वर्तते। तादृशी शक्तिः भगवता अत्र दत्ता। सा शक्तिः कथं धर्तव्या, कथम् उपयोक्तव्या इत्यत्र ऋषीणाम् एतदासीत्। अहं धर्मसूरिसाहित्यरत्नाकरम् इति ग्रन्थस्य उपरि अहं रिसर्च् कृतवान्। अहं 14 शताब्दीयः विद्यानाथसमकालिकः इति केचन वदन्ति। मया तु किञ्चित् 17 स्थापितः, सत्यं तु कोऽपि न जानाति। सः स्वकीय ज्येष्ठपितरं वदति, वेदावधानिनं कथयति। पदक्रम जटाक्षरक्रम पदक्रम आरोहणावरोहणाध्वनि अवधान चक्रवर्तीत्यभिधया। वेदावधाने अवधान चक्रवर्ती इति तस्य ज्येष्ठपितुः एकं बिरुदमासीत्। तत् बिरुदं स्वीकृत्य समग्रभारते अटितवान्, वेदावधानानि कृतवान् इत्यादि तत्र। अनन्तरं भवन्तः पश्यन्ति चेत् विलोमपाठेषु विकृतपाठेषु पदानि आवृत्तानि भवन्ति। 1 2 2 1 1 2 1 2 2 1 1 2 1 1 2 3 3 1 2 1 2 2 1 3 1 2 3 एवं रूपेण जटा घना इत्यादीनां मैथमेटिक्स् वर्तते। पश्चात् मैथमेटिक्स् विना न भवति। अत एव 100 जनाः एकरूपेण वदन्ति। परन्तु तत्र अनुलोमविलोमयोः सन्धिभेदाः, स्वरभेदाः, एतत् सर्वं कम्प्यूटरैस् कृतम् अस्माकं वेदावधानिभिः, वेदपाठिभिः, सामान्यगणपाठिभिः। अतः पूर्वकाले स्वयं वयं बुद्धिमेव लैब्ररी रूपेण, बुद्धिमेव कंप्यूटर रूपेण, बुद्धिमेव एआई रूपेण, डीकोडिंग रूपेण बुद्धेरेव ट्रेनिंग दत्वा तज्जनित उपकारं प्राप्तवन्तः अस्माकं पूर्वपुरुषाः। वयं कालक्रमेण कलियुगप्रभावात् आहारशुद्धिर्नास्ति, सत्त्वशुद्धिर्नास्ति, प्रज्ञाशुद्धिर्नास्ति। अतः सर्वं विनाश्य वयम् इदानीं केवलं पराधीना जाताः पाश्चात्य वैज्ञानिक प्रकाराणाम् अभिनन्दने एव निरताः वर्तामे। अतः वेद अवधानमिति महाराष्ट्रतः आन्ध्रदेशतः अपि कोऽपि कुर्वाणः आसीत्। अमुकमन्त्रे अमुकमण्डले अमुकसूक्ते अमुकमन्त्रे अमुकाक्षरं किम् इत्युक्ते झटिति सः वदति का या चा इति। एवम् अहं दृष्टवान्, तं जनं साक्षात् अहं दृष्टवान् बाल्ये। तद्वत् विभिन्न विभिन्न अवधानानि, भाषावधानम् अधिकृत्य अहम् अधिकं न कथयामि। सम्पदानन्दमिश्रा महोदयेन सह संवादः एकवारम् आसीत्। तदानीम् एकं पुस्तकमपि तेनैव सम्यक् रूपेण मत्तः विषयं स्वीकृत्य सम्यक् रूपेण सः प्रस्तुतीकरणं कृतवान् आसीत्। अतः तत्र तु बहुविध वैचित्र्याणि सन्ति। यत् साङ्केतिक अवधानेष्वपि नेत्रावधानं मया दृष्टं। पूर्वम् एकवारं द्वौ कुर्वाणौ आस्ताम्। एवमेव बहुविध अवधानेषु। अतः इदानीम् अभिनवमेतत् घण्टावधानमिति। तत्र इमे अत्यन्त बालिकाः 4 भाषल्लोनु अपि च ज्येष्ठ मातृद्वयमपि अत्र सङ्गतं वर्तते। अतः अतीव सर्वे अभिनन्दामि यथोचितं।
एवमेव कौशलानि वर्धन्तां कौशलेभ्यः अस्मदीयभारतीयकौशलानाम् अभिवर्धने अपि दृष्टिः देया भवति। अधिकं तु अद्य कथयितुमपि न शक्नोमि, वस्तुतः न जानाम्यधिकम् इति स्नेहेन आहूतवन्तः आगन्तव्यमित्यागतवान् अस्मि। सर्वान् यथोचितम् अभिनन्द्य एतादृशमवसरं दत्तवद्भ्यः कुलपतिमहाभागेभ्यः सप्रश्रयं धन्यवादान् विनिवेद्य सम्पदानमिश्र महोदयं यथोचितं सम्भाव्य शुक्लमहोदयं मोहन महोदयं च यथोचितं सम्भाव्य विरमामि। धन्यवादाः, नमस्कारः। बहु धन्यवादाः। अत्यन्तम् अमूल्यानि वाक्यानि दत्तवद्भ्यः महामहेभ्यः श्रीमद्भ्यः कुटुम्बशास्त्रवर्येभ्यः अस्माकं सर्वेषां नमस्काराः समर्प्यन्ते इति स्वीकुर्वन्तीति महात्मानं प्रार्थये। इतः परं संस्कृतभाषायां పదం దత్త ఈ వర్గంలో మీరు ఎవరు కొడతారు దీన్ని? అసలు కొట్టిన వాళ్ళు ఎవరు చెప్పండి? ఇప్పుడు దాకా కొట్టిన వాళ్ళు చూడండి, ఎవరు కొడతారు చూడండి. కొట్టిన వాళ్ళు కొట్టండి. నువ్వు ఇదాక సౌండ్ తగ్గింది అనుకున్నాం కదా, నువ్వు కొడతావా? चेत् गच्छन्तु। अस्माकं दुःखं त्यक्त्वा विसृज्य सुखस्थानं गच्छन्तु। సంస్కృతం పదం కొడుతోంది అమ్మాయి. సౌండ్ తగ్గింది, సౌండ్ తగ్గుతోంది మళ్ళీ. అది సరిగ్గా చూడలేదు. చూసావా? అది నాకేం చూసావా? రెండో అక్షరం మళ్ళీ కొట్టి. ఓకే, సరిపోయింది. రథయాత్ర. చిత్తరంజన్ నాయక్ మహోదయన దత్తం. రథయాత్ర. ఆచార్యः బలిచక్రవర్తి మహోదయన అయం శబ్దः దత్తः. మీరు తయారు చేసేవాడి ఆ కాగితం రాష్ట్ర నిరర్థక శబ్దాన్ని. సంతోషము. సంతోషము. ఓకేనండి. లాస్ట్ ఇంకా ఇవ్వచ్చు.
అనౌన్స్ చేయండి, ఎవరు ఇచ్చారు అనౌన్స్ చేయండి. కే సూర్యనారాయణ. మీరు ఇంకా తమిళం ఇవ్వలేదు, కన్నడం ఇవ్వలేదు, ఇంగ్లీష్ హిందీ ఇవ్వలేదు. అవి మా పట్ల నిరర్ధకాలే. మాకు తమిళం రాదు, కన్నడం రాదు, మాకు నిరర్ధక పదాలే అవుతాయి. అందరూ ఎలర్ట్గా ఉండాలి, ఎలర్ట్గా ఉండాలి అందరూ కూడా. విద్యార్థి. విద్యార్థి అయ్యా. ఇప్పుడు సరైన సరికొట్టు సౌండ్ వచ్చినప్పుడు సరియు ఇది ఇప్పుడు అన్నపూర్ణ గారు చెబుతారా? ఇవ్వండి. ఎన్ని అక్షరాలు ఇచ్చింది? 3 అక్షరాలు. ఓకే. కొట్టచ్చు. రెండో అక్షరం కొట్టు, రెండో అక్షరం. ఎవరు చెబుతారు? చెప్పు మేఘన. సంగీతం. సంగీతం. ఏమండి సరిపోయిందా? ఈసారి ఇటు ఇవ్వండి, మీరు కొడతారు. ఈసారి అన్నపూర్ణ గారు కొడతారు. ఇటు ఇవ్వండి. అందరూ కొట్టినట్లేనా? ఇక్కడికి మీరు అందరూ కొట్టినట్లేనా? కొట్టలేదా? ఈసారి కొడుదు కానీ, ఇది ఈసారి కొడుదు కానీ. నువ్వు కొట్టావు కదా, మీరు ఇద్దరు కొట్టేశారు. ఇలా చివరి పట్టుకుంటా అమ్మా. ఇచ్చారు, పదం ఇచ్చారా? ఓకే. చెప్పకూడదు, ఎవరు చెప్పకూడదు.
పొద్దులాగా ఎన్ని అక్షరాలు అయిపోయిందా మీకు కొట్టాలా చెప్పండి. ఏకాదశి. ఏకాదశి ఇవాళ ఏకాదశి కదా, వెరీ గుడ్. లక్ష్మణ మహోదయ. సంస్కృతం. వీళ్ళు కొడతారు ఈసారి, కొట్టేది వీళ్ళు. అమ్మాయి ఏమో ఎవరు చెబుతారు? దేవస్మిత. ఏమమ్మా? దేవస్మిత్. స్మిత్ చక్కగా పొల్లే కొట్టారు కదా. ఎవరు ఇచ్చారండి ఇది? ఓకే, మాధవరావు మహోదయ. ఓకేనండి, ఓకే ఓకే. ఇంకెవరు? ఈసారి చిన్న పదం ఇవ్వండి, అమ్మాయి కొడుతుంది. చివరి అమ్మాయికి ఇంకా అమ్మాయి కూడా కొట్టాలి. తీసుకో, పళ్ళని తీసుకో, పళ్ళని తీసుకో. ఎవరు మీరు చెప్పిన పర్లే, మీ మా గడిపై కనకూడదమ్మా. వీళ్ళు వీళ్ళకు చూసుకో, పదం చూసుకోలేతే పర్లేదు. పరమాత్మ. పరమాత్మ, వెరీ గుడ్. ఓకే ఓకే. ఎస్, అటు ఇటు ఇవ్వండి, కొట్టవలసింది. కొడతావా? ఓకే.
మిసెస్ విసి గారు చాలా ఉత్సాహంగా ఉన్నారు. పదం చూడండి సార్, పదం చూడండి, పదం చూడండి సార్. ఓ పని చేయండి, మళ్ళీ మొదటి నుంచి కొట్టండి. మళ్ళీ తెలిసిందా? ఈ ఎక్కడ కొట్టాలా? ఫస్ట్ నుంచి కొట్టండి సార్. పదం సార్, అన్య భాషా పదం కదా, కొంచెం జాగ్రత్తగా చూసుకోండి అమ్మా. దానికి అర్థం ఉండదు, మీరు చెప్పడమే, పదం చెప్పడమే అర్థం, మన భాష కాదు, అందుకోసం. నన్న దేశ. నన్న దేశ ఏమండి? ఓకే అండి, థ్యాంక్ యూ వెరీ మచ్. అయ్యా, ఇంకెవరైనా ఉత్సాహవంతులు ఉన్నారా? చాలా ఓకే, తప్పకుండా. एतावत्पर्यन्तं दिनद्वयस्य यः श्रमः एताभिः निर्वोढः स च अस्माभिः अधुना दृष्टः. तस्य प्रतिफलं किमिति अस्माभिः एतावत्पर्यन्तम् अवलोकितं. तदर्थं सर्वेषां पक्षतः, विश्वविद्यालयपक्षतः, कार्यक्रमपक्षतः एतासां सर्वासां कृते अभिनन्दनानि. एवमेव अद्य मुख्यातिथित्वेन समागताः सन्ति आचार्याः वेम्पटि कुटुम्बशास्त्रिवर्याः. तेषां सम्माननं कुर्वन्तु इति अस्मत् कुलपतिवर्यान् आचार्यान् GSR कृष्णमूर्तिवर्यान् सम्प्रार्थे. एवमेव सेण्टर् फॉर ह्यूमन् सैन्सेस् निदेशकाः भवन्ति आचार्याः सम्पदानन्दमिश्रवर्याः. तानपि सम्प्रार्थे वेदिकाम् अलङ्कृत्य आगतानां मुख्यातिथीनां सम्माननं कुर्वन्तु इति. अन्यैका प्रार्थना विद्यते. याः अत्र एवमेव अतिथिवर्यान् सम्प्रार्थये. गुरूणाम् अपि च तेषां शिष्याणामपि प्रमाणपत्रवितरणं स्वकरकमलाभ्यां कुर्वन्तु इति. अतः मुख्यातिथिवर्यान् सम्प्रार्थये एतेषां सर्वेषां कृते प्रमाणपत्रमपि यच्छन्तु इति. प्रशिक्षकाः भवन्ति. दिनद्वयं यावत् श्रमम् ऊढ्वा एतासां सर्वासां कृते घण्टावधानस्य क्रमं सम्यक् बोधयित्वा अस्माकं पुरतः विराजमानाः सन्ति आचार्य महादेव मणिमहोदयाः. तेषां सम्माननं कुर्वन्तु इति आगतान् अतिथीन् सर्वान् सम्प्रार्थये. కూర్చోండి.
एवमेव अन्नपूर्णा महोदयामपि सम्प्रार्थये कृपया तत्रैव उपविश्य अस्माकं लघुसम्माननं स्वीकुर्वन्तु इति। तासां सम्माननं कर्तुम् अस्मत् कुलपतिवर्याणां धर्मपत्नीं सम्प्रार्थये लक्ष्मीमहोदयां तासामपि सम्माननं कुर्वन्तु इति। एवमेव विद्यार्थिन्यां सर्वासां कृते सम्प्रति प्रमाणपत्रवितरणं भविष्यति। तत्र अस्मत् कुलपतिमहोदयानां धर्मपत्नी लक्ष्मीमहोदया तासां सम्माननं कुर्वन्तु इति अतिथीन् सम्प्रार्थये। तासामेव सम्माननं कुर्वन्तु इति, लक्ष्मीमहोदयानामेव सम्माननं कुर्वन्तु इति सम्प्रार्थये। మీకే మేడం మీకే ఇప్పుడు స్టూడెంట్స్ అందరికీ సమ్మానం మేడం. लेंगे तथैव अस्य कार्यक्रमस्य प्रशिक्षकाः महादेवमणिमहोदयाः सन्ति। तेषां धर्मपत्नी अन्नपूर्णा महोदया अपि प्रथमे गणे उपविष्टा आसीत्। अतः तस्याः कृते अपि तासां सम्माननं कुर्वन्तु इति सम्प्रार्थये। प्रियं वद, प्रथमगणात् प्रियं वद। अस्माकं विशिष्टाद्वैतवेदान्तविभागस्य अध्यक्षाः सन्ति राघवन् महोदयाः। तेषां पुत्री इयं प्रियं वद। न महोदयः सम्प्रति नास्ति अत्र। मेघना मेघना संयुक्ता इति एकस्मात् परिवारात् एव आगच्छतः द्वे अपि। अग्रिमा भवति हिरण्मयी। अस्माकं रङ्गनाथन् महोदयानां पुत्री। तेपि अत्रैव सन्ति। आचार्यान् सम्प्रार्थये कृपया वेदिकाम् आगच्छन्तु इति। मैडम अपि आगतवती, कृपया वेदिकां प्रति आगच्छन्तु। हो अन्तिमा भवति सरयू। अस्माकम् आचार्य सच्चिदानन्दमूर्ति महोदयस्य
भगिन्याः पुत्री अस्ति। एकं सामूहिकं चित्रं स्वीकुर्मः। संखायप्रमुखाः आचार्याः ते अपि घण्टावदनस्य प्रस्तुतिः या अस्माभिः एतावत्पर्यन्तम् अवलोकिता, तया सह बालावध